स्तोत्रम् ओङ्कारार्णवमध्यगे त्रिपथगे ओङ्कारबीजात्मिके ओङ्कारेण शुभकरे ओङ्कारबिन्दुप्रिये ओङ्कारे जगदम्बिके शशिकले ओङ्कारपीठस्थिते दासोऽहं तव पादपद्मयुगणं वन्देऽखिलाण्डेश्वरी ह्रीङ्कारार्णवमध्यनिलये ह्रीङ्कारवर्णात्मिके ह्रीङ्काराब्धिसुचारुचान्द्रकदरे ह्रीङ्कारनादप्रिये ह्रीङ्कारे त्रिपुरेश्वरी सुचरिते ह्रीङ्कारपीठस्थिते दासोऽहं तव पादपद्मयुगलम् वन्देऽखिलाण्डेश्वरी श्रीचक्राङ्कितभूषणोज्ज्वलमुखे श्रीराजराजेश्वरी श्रीकण्ठार्थशरीरभागनिलये श्रीजम्बुनाथप्रिये श्रीकान्तस्य सहोदरे सुमनसे श्रीबिन्दुपीठप्रिये दासोऽहं तव पादपद्मयुगलम् वन्देऽखिलाण्डेश्वरी कस्तूरी तिलकोज्ज्वले कलिहरे क्लीङ्कारबीजात्मिके कल्याणी जगदीश्वरी भगवती कादम्बवासप्रिये कामाक्षी सकलेश्वरी शुभकरे क्लीङ्कारपीठस्थिते दासोऽहं तव पादपद्मयुगलम् वन्देऽखिलाण्डेश्वरी नादे नारद विनुते, नारायणी मङ्गले नानालङ्कृतहारनूपुरधरे नासामणिभासुरे नानाभक्तसुपूज्यपादकमले ना मध्यस्थले दासोहं तव पादपद्मयुगलम् वन्देऽखिलाण्डेश्वरी श्यामाङ्गीशरदिन्दुकोटिवदने सिद्धान्तमार्गप्रिये शान्ते शारदविग्रहे शुभकरे शास्त्रादिषड्ढश्चने शर्वाणी परमात्मिके परशिवे प्रत्यक्षसिद्धिप्रदे दासोऽहं तव पादपद्मयुगलं वन्देऽखिलाण्डेश्वरी माङ्गल्ये मधुर प्रिये मधुमति माङ्गल्यस्तोत्रोज्ज्वले माहात्माश्रवणे सुते सुतमयि माहेश्वरी चिन्मयि मान्धातृप्रमुखादिपूजितपदे मन्त्रार्थसिद्धिप्रदे दासोऽहं तव पादपद्मयुगलम् वन्देखिलाण्डेश्वरी तत्त्वे तत्त्वमयि परात्परमयि ज्योतिर्मयी चिन्मयी नादेनादमयी सदा शिवमयि तत्त्वार्थसारात्मिके शब्दब्रह्ममयी चराचरमयी वेदान्तरूपात्मिके दासोऽहम् तव पादपद्मयुगलम् वन्देऽखिलाण्डेश्वरी कदम्बवृक्षमूले त्वम् वासिनि शुभतारिणी धराधरसुते देवि मङ्गलं कुरु शङ्करी ध्यात्वा त्वां देवि दशकं ये पठन्ति भृगोर्धिने तेषां च धनमायुष्यमारोग्यं पुत्रसम्पदः इति स्तोत्रम्